वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालाया कृते हार्दिकं स्वागतं व्याहरामि। अहम डॉक्टर एस टी के श्रीरंगाचार्यलु आंध्रदेशे राजमहेंद्रनगरे संस्कृत कलाशालायाः अध्यक्ष पदवी निरूह्य इदानीं निवृत्तोऽस्मि। अद्य तावत् सर्वतंत्र स्वतंत्रस्य भट्टोजिदीक्षितकर्तृकस्य वैयाकरणमतोन्मज्जन नामक कारिका ग्रंथस्य व्याख्यानभूते भूषणसारग्रन्थे कतिचन मुख्यांशाः प्रस्तौमि। फलव्यापारयोः विशेषण विशेष्यभावः एवम् आख्यातार्थकारस्य मयप्रकारः प्रकृतिप्रत्यार्थयोः प्रत्यार्थस्य प्राधान्यमिति न्यायस्य विवरणं भावप्रधानमाख्यातमिति निरुक्तकारवचनस्य विवरणं पश्चिमगोधावती इति तयन्तद्वैगतवाक्ये बोधप्रकारः इत्येते विषयाः अत्र वर्तन्ते। प्रथमतः फलव्यापारयोरुभयोरपि विशेषणत्वं विशेष्यत्वञ्च इति वैयाकरणसिद्धान्तः। पचति गच्छति एधते इत्यादौ फलव्यापारौ उभावपि धात्वर्थौ। तयोर्मध्ये कस्य वा विशेष्यत्वं नाम प्राधान्यं कस्य विशेषणत्वम् इति शङ्कायाम् उभयोरपि विशेषणत्वं विशेष्यत्वञ्च कथमिति चेत् चैत्रः तण्डुलं पचति रामः वनं गच्छति इत्यादि वाक्यानां अर्थबोधः पदार्थबोधं विना न सम्भवति। अतः प्रथमतः पदार्थबोधः ततः वाक्यार्थबोधः सञ्जायते। वाक्यार्थश्च पदार्थानां परस्परविशेषण विशेष्यभावरूपं तथा च विशेष्यनिष्ठं इतरपदार्थनिष्ठविशेषणतानिरूपितविशेष्यत्वञ्च वाक्यार्थ इति फलति। यथा राज्ञपुरुषः गच्छति अस्मिन् वाक्ये राजादिनिष्ठप्रकारतानिरूपितपुरुषनिष्ठविशेष्यत्वं वाक्यार्थः। तस्मात् चैत्रः तण्डुलं पचति इत्यादावपि वाक्यार्थः परस्परविशेषणविशेष्यभावापन्न एव। पचति गच्छति इत्यादि दिगन्तेषु फलं विकृत्यादि कर्तृनिष्ठभूत्कारादिः व्यापारः एवमस्थिते कर्तृप्रत्ययसमभिव्याहारे नाम चैत्रस्तण्डुलं पचति इत्यत्र चैत्रनिष्ठः तण्डुलकर्मकः विकृत्यनुकूलो व्यापारः इति फलापेक्षया व्यापारस्य प्राधान्यात् तत्र फलं विशेषणं व्यापारस्तु विशेष्यम्। अतः फलनिरूपितप्राधान्यवान् व्यापारः इति वाक्यार्थसम्पन्नः। पचिते तण्डुलश्चैत्रेण इति कर्मदिगन्तेऽपि चैत्रकर्तृकः तण्डुलाश्रयः विकृत्यनुकूलो व्यापारः इति व्यापारस्य विशेष्यत्वमेव। कर्मकृत्समभिव्याहारे पक्वस्तण्डुल इत्यादौ व्यापारजन्य विकृत्याश्रयाभिन्नस्तण्डुलः इति बोधोदयात् फलस्यैव प्राधान्यमिति तस्यैव विशेष्यत्वम्। अत एव फलव्यापारयोः धातुरिति प्रथमश्लोके फले प्रधानं व्यापारः इति फलनिरूपितप्रधानवान् व्यापारः इत्येको अर्थः।
अत्र व्यापारस्य विशेष्यत्वं परस्य तु विशेषणत्वमेव परस्य विशेष्यत्वमिति तन्त्रेण उभयार्थः तस्मात् परव्यापारयोरुभयोरपि विशेष्यत्वं विशेषणत्वं च न कर्मणिभावे च कर्मकेभ्यः इति सूत्रेण कर्तृकर्मणोः देहकयोर्द्विवचने एकवचने इति सूत्रेण एवं बहुषु बहुवचनम् इति सूत्रेण च तथा वर्तमाने लटु परोक्षे लटु अनद्यतने लुटु इत्यादि सूत्रैश्च कर्तृकर्मसङ्ख्याकाराणां तेऽर्थत्वं सूत्रकारेण भगवता पाणिनिमहर्षिणा उपदिष्टम्। तत्र कर्तरिलकारे कर्ता निष्टत्वसम्बन्धेन धात्वर्थव्यापारे अन्वेति कर्मप्रत्यये चैत्रेण पच्यते तण्डुलः इत्यादौ कर्म धात्वर्थबले निष्टत्वसम्बन्धेन विशेषणम्। एवम् आख्यातार्थकर्तृकर्मणोः प्रकृत्यर्थे धात्वर्थे विशेषणतया अन्वेति। संख्या तु कर्तृप्रत्यये आख्यातार्थकर्तृविशेषणतया अन्वेति कर्मप्रत्ययेऽपि आख्यातार्थकर्मणि विशेषणतया एव अन्वेति। यद्यपि कर्तृकर्मणोरिव प्रकृत्यर्थे धात्वर्थे अन्वेतुं शक्यते तथापि समानप्रत्ययोपात्तत्वात् इति ज्ञायेन तथा अन्वेतुं शक्यते इति उक्तम्। अतः धात्वर्थापेक्षया प्रत्यासत्यतिशयसत्वात् प्रत्यार्थे धर्मिणि एव नाम प्रत्यार्थकर्तरि प्रत्यार्थकर्मणि च प्रत्यार्थसङ्ख्यायाः अन्वयो युक्तः तथा च समवायसम्बन्धेन आख्यातार्थसङ्ख्याप्रकारकबोधं प्रति आख्यातजन्यकर्तृविषयक उपस्थितिः कारणौ इत्येवं कार्यकारणभावः भारति। एवं समवायसम्बन्धेन आख्यातार्थसङ्ख्याप्रकारकबोधं प्रति आख्यातजन्यकर्मोपस्थितिः कारणम् इति कार्यकारणभावः व्यापारपदेन आत्मनिष्ठः कृतिरूपः यत्नः शरीरनिष्ठः भूत्कारादिश्च व्यापारः ग्राह्यः इति नैयायिकानाम् आशयः। तदुक्तरीत्या कृतिरूपयत्नः शरीरनिष्ठभूत्कारादिः इत्येवं व्यापारद्वयं स्वीक्रियते तैः तद्वत्येव च पचिति इत्यादिव्यवहारात्। अतः आख्यातस्य कृतौ शक्तिः कृतित्वं तु जातिरूपं शक्यतावच्छेदकं समानप्रत्ययोपात्तत्वेऽपि आख्यातार्थसङ्ख्यायाः प्रथमान्तार्थे एव अन्वयः वक्तव्यः। यतो हि चैत्रस्तण्डुलं पचति इति कर्तराख्याते आख्यातार्थसङ्ख्यायाः प्रथमान्तार्थे आश्रयतासम्बन्धेन अन्वयः प्रथमान्तार्थे कर्माख्याते चैत्रेण तण्डुलः पचते इत्यादावपि आख्यातार्थसङ्ख्यायाः प्रथमान्तार्थे तण्डुले आश्रितासम्बन्धेन अन्वयः युक्तः। तथा च आख्यातार्थसङ्ख्याप्रकारकबोधे प्रथमान्तपदयन्योपस्थितिहेतुरिति कार्यकारणभावः स्वीकर्तव्यः इति। परन्तु नैयायिकोक्तस्य कार्यकारणभावस्य चन्द्रैव मुखं दृश्यते इत्यादौ अव्याप्ति रूपदोषः प्रसज्यते। यतोहि तस्मिन् चन्द्र इति प्रथमान्तपदं तत्र आख्यातार्थसङ्ख्यायाः मुखे इव चन्द्रेपि अन्वयः वक्तव्यः तस्यापि प्रथमान्तोपस्थापितत्वात् एवं देवदत्तः भुक्त्वा व्रजति इत्यादौ देवदत्तार्थे इव भुक्त्वेति क्त्वा प्रत्यान्तार्थेऽपि प्रथमान्तार्थस्य अन्वयः प्रसज्यते।
भुक्त्वा इच्छित्र भुजधातुः समानकर्तृकयोः पूर्वकाले इति सूत्रेण क्त्वाप्रत्यये तस्मात् सुप्रत्यये त्वान्तस्य त्वातोसुनकुसुनः इति सूत्रेण अव्ययसंज्ञायाम् अव्ययादाप् सुपः इति सूत्रेण सुपः लोकि तस्य प्रत्ययरक्षणेन पुनः सुबद्धत्वम् आयाति एवं देवदत्त इतिवत् भुक्त्वेति च प्रथमान्तपदमपि आख्यातार्थसङ्ख्यायाः नयापत्तिः तद्दोषवारणा एव अन्य अविशेषणे भूते इति विशेषणं प्रथमान्तपदयन्योपस्थितिरिच्यत्र देयम् इति गौरवं च आपद्यते नैयायिकपते तथा कृतेऽपि त्वाप्रत्यान्तार्थस्य वर्जनक्रियायाम् उत्तरकालिकत्वसंसर्गेण विशेषतया न तत्र आख्यातार्थसङ्ख्यापत्तिरूपो दोषः वर्तते इति तैः उक्तं तथापि सम्बुध्यन्ते दोषः प्रसज्यते हे चैत्र मैत्रो ग्रामं गच्छति इति वाक्ये आख्यातार्थसङ्ख्यायाः प्रथमासम्बुध्यन्तार्थेऽपि अन्वयापत्तिः तदर्थं पुनः सम्बुध्यन्तभिन्नस्या इति विशेषणौ देयौ एवं रीत्या विशेषणप्रधाने भावस्य कार्यकारणभावस्य अनवस्थापत्तिः अतिगौरवञ्च नैयायिकमते आपद्यते अतः आख्यातार्थसङ्ख्यायाः प्रथमान्तार्थे अन्वयः अयुक्त एव तस्मात् आख्यातार्थसङ्ख्यायाः कर्तृप्रत्यये कर्तरि कर्मप्रत्यये कर्मणि च अन्वयः न्याय्य एव समानप्रत्ययोपात्तत्वात् इदानीं कर्तृकर्मसङ्ख्याकालाः तेऽर्थयति वैयाकरणमतमनुसृत्य आख्यातार्थकालस्य धातर्थव्यापारे एव अन्वयः स्वीकर्तव्यः यतोहि पचति गच्छति अभूत् एधते इत्यादौ कर्तृकर्मसङ्ख्याकालाः प्रत्यार्थाः तत्र आख्यातार्थकालस्य धातर्थव्यापारे अन्वयः यतोहि वर्तमाने लटु इत्यत्र धातोरित्यधिक्रियते तच्च धातुपदं न स्वरूपपरं किन्तु अर्धपरमेव अतः धातुपदं धात्वर्धपरं धात्वर्धस्तु परं व्यापारश्च तयोर्मध्ये व्यापारस्य प्राधान्यात्तु धात्वर्धे इत्यस्य व्यापारे इत्यर्थः आयाति अतः आख्यातार्थकारस्य धात्वर्थव्यापारे एव अन्वयः यद्यपि समानप्रत्ययोपात्तत्वात्तु सङ्ख्यावत् कारस्यापि आख्यातार्थकर्तरि आख्यातार्थकर्मणि च अन्वयः इति वक्तुं युक्तौ परन्तु तथा सति अतीतभावनाके कर्तरि पाकानुकूलव्यापार अवगमनानन्तरमपि कर्तृवर्तमानत्वेन चैत्रस्तण्डुलं पचति इति प्रयोगापत्तिः चैत्रस्तण्डुलं पचति अथवा चैत्रः तण्डुलम् अपाक्षीत् इति साधुप्रयोग अनापत्तिश्च चैत्रस्तण्डुलं पचति इति सिद्ध्यति परन्तु तत्तु न इष्टः अयिष्टञ्च आपद्यते किञ्च चैत्रस्तण्डुलम् अपाक्षीदिति साधुप्रयोग अनापत्तिश्च किञ्च पाक अनारम्भदशायां कर्तृसत्त्वे पचति इति प्रयोगापत्तिः पक्ष्यति इति भविष्यत्कालिकप्रयोग अनापत्तिश्च अतः आख्यातार्थकारस्य
धातर्धव्यापार एव अन्वयः न्यायः। यदि भी फलमपि धातर्थः न तत्र कारस्य अन्वयः यतो हि फलस्य अनुत्पत्तिदशायां व्यापारसत्त्वे फलस्य असिद्धत्वात् तदा पचतीति प्रयोगः न सिद्ध्येत्। अपि तु पच्यतीति भविष्यत्कारिकप्रयोग आपत्तिः अतः कालस्य न फले अन्वयः वक्तव्यः। यद्यपि आख्यातार्थकालस्य धातर्धव्यापारान्वये आमवातजडीकृतकलेवरे उत्थानानुकूलयत्नसत्त्वात् तत्र फलाभावेपि अयमुत्तिष्ठति इति प्रयोगापत्तिः। तत्र आमः नाम रोगविशेषः। तेन जडीकृतं कलेवरौ यस्य सः आमवादजडीकृतकलेवरः। उत्थानं नाम ऊर्ध्वदेशसंयोगः। तदनुकूल यत्र रूपव्यापारस्य विद्यमानत्वेन अयमुत्तिष्ठति इति प्रयोगापत्तिः। फले कालस्य अन्वयस्वीकारे तु फलस्य उत्थानस्य अनुत्पत्तेरिति न दोषः। तथापि आमवादजडीकृतकलेवरे उत्थानानुकूलव्यापारः वर्तत इति अन्यस्य पुरुषस्य ज्ञातुं शक्यत्वात् तदा अयमुत्तिष्ठति इति प्रयोगस्य अवकाशः एव नास्ति। यदि परकीययत्नस्य अप्रत्यक्षत्वेपि किञ्चित् चेष्टादिना अवगतौ तु तदा ज्ञानसम्भवात् तु अयमुत्तिष्ठति शक्त्यभावात् परन्तु न जायते इत्येवं प्रयोगः लोकप्रसिद्धः। वस्तुतः आमवादजडीकृतकलेवरीययत्नः न उत्थानानुकूलोऽपि न उत्थानानुकूलः अपि तु तदुद्देश्यक एव। अतः अयमुत्तिष्ठति इति प्रयोगस्यैव असम्भवः। किन्तु यतते इत्येव प्रयोगस्तु साधु। इदानीं प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायस्य विवरणं प्रस्तौमि। धात्वर्थतिङर्थयोर्मध्ये तिङर्थस्तु विशेषणम् इति तस्य विशेषणत्वम् उक्तम्। फलव्यापारयोर्धातुराश्रये तु तिङस्पृताः फले व्यापारं प्रधानं तिङर्थस्तु विशेषणम् इत्युक्तम्। यद्यपि प्रकृतिप्रत्ययौ सहार्धं ब्रूतः तयोः प्रत्ययार्थस्य प्राधान्यम् इति मीमांसकोक्तन्यायमनुसृत्य तिङर्थस्यैव प्राधान्यं वक्तव्यं न तु प्रकृत्यर्थस्य धात्वर्थस्य। तस्य न्यायस्य अयमर्थः प्रकृतिप्रत्ययौ अर्थौ सहब्रोतः नाम एकोपस्थितिविषयकुरुतः न तु भेदेन। तत्र च प्रकृत्यर्थापेक्षया प्रत्ययार्थस्य प्रत्यययज्ञबोधविषयस्य प्राधान्यो विशेषतया प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्यययज्ञोपस्थितिः हेतुरिति एतादृशव्युत्पत्तिसिद्धोऽयं कार्यकारणभावः फलति। अस्य प्राचीनन्यायस्य अनुवादक एव प्रकृतिप्रत्यार्थयो प्रत्यार्थस्य प्राधान्यमिति आधुनिकवचनम्। तस्मात् तादृशन्यायमनुसृत्य तिङर्थस्यैव प्राधान्यं वक्तव्यं वैयाकरणैरपि। तथापि भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तकाराणां यास्कमहर्षिणां वचनमनुसृत्य तिङर्थापेक्षया धातुर्थप्राधान्यमेव अध्यवसीयते।
तत्र भाव प्रधानमिति आख्यातस्य लक्षणम्। आख्यायते सर्वप्रधानीभूतः अर्थः अनेना इति व्युत्पत्त्या आख्यात शब्दस्य धातुः इत्यर्थः न तु तिङ्प्रत्ययः। सप्तप्रधानानि नामानि इति नामलक्षणं। नमन्ति आख्यातशब्दे गुणभावेन, नमयन्ति वा स्वार्थं भावनां प्रति इति तदर्थः। अत एव गुणादियो बहुणि इति सूत्रव्याख्यानावसरे वैयाकरणशाकटायनस्य मतं नैरुक्तानां सिद्धान्तञ्च प्रतिपादयन् महाभाष्यकारः आह सर्वनामधातुजमाह निरुक्ते व्याकरणे शकटस्य च स्तोकम् इति। तस्मात् धात्वर्थस्यैव प्राधान्यं, तिङर्थस्तु विशेषणमेव। अयमत्र सारांशः। फलव्यापारौ धातुवाच्यौ, कर्तृकर्मसङ्ख्याकालाः तिङ्प्रत्ययवाच्याः, कर्तृप्रत्ययसमव्याहारे व्यापारस्य विशेष्यत्वं, फलस्य विशेषणत्वं, कर्मप्रत्ययसमव्याहारे फलस्य विशेष्यत्वं, व्यापारस्य विशेषणत्वं। फलव्यापारयोर्मध्ये व्यापारस्यैव प्राधान्यं, धात्वर्थतिङर्थयोः धात्वर्थस्यैव प्राधान्यं, न तु तिङर्थस्य। अतः प्रकृत्यर्थविशेष्यकबोधः, तत्रापि व्यापारविशेष्यकबोधः। प्रकृतिप्रत्ययार्थयो प्रत्ययार्थस्य प्राधान्यम् इति तु उत्सर्ग एव, न सार्वत्रिकः। भावप्रधानमाख्यातमिति निरुक्तस्मृतिबलात् भूवादिसूत्रस्थभाष्यकारवचनाच्च तथा गुणादियो बहुमिति सूत्रस्थभाष्यकारवचनाच्च वैयाकरणानां प्रागुक्तः सिद्धान्तपक्षः नाम धात्वर्थस्यैव प्राधान्यमिति तत्तु ज्ञायमेव। इदानीं पश्चिमृगो धावति इत्यादि अनेकस्तिगन्तस्थलेषु बोधप्रकारः कथम् इत्येवं विचारः। चैत्रस्तुण्डलं पचति इत्यादौ तिङ्प्रत्ययेन सामान्यरूपेण कर्ता बोध्यते। अनन्तरं निर्विशेषणसामान्यविधिन्यायेन स च कर्ता कः इति विशेषाकाङ्क्षायां स कर्ता चैत्र एव इति चैत्रपदनिर्देशेन बोध्यते। तथा च तिङर्थस्य कर्तुः प्रथमान्तेन चैत्रपदेन अभेदेन अन्वयः। यद्याख्यातार्थस्य धर्मिणः कर्त्रादेः प्रकृत्यर्थापेक्षया नाम धात्वर्थापेक्षया प्रधानत्वे प्रकृत्यर्थप्रकारकप्रत्ययार्थविशेषिकबोधोत्पत्तिः। तर्हि भावप्रधानमाख्यातम् इति स्मृतिविरोधः प्रसज्यते। अतः आख्यातार्थापेक्षया धात्वर्थस्यैव प्राधान्यम् अङ्गीकार्यम्। अत एव पश्चिमृगो धावति इत्यादि तिङन्तद्वयघटितवाक्ये पणिभाष्यसिद्धवाक्येकवाक्यता सिद्ध्यति। प्रकृत्यर्थमुख्यविशेष्यत्वात् एकमृगाभिन्नाश्रयिका या वर्तमाना धावनक्रिया तत्कर्मकं यदिष्टसाधनीभूतं दर्शनं तदनुकूला त्वत्कर्तृका क्रिया इत्येवं रीत्या पदैकवाच्यता सिद्ध्यति। प्रकृत्यर्थप्रकारकप्रत्ययार्थविशेषकबोधस्वीकारे तु धावनक्रियाश्रयाभिन्नः मृगः, दर्शनानुकूलक्रियाश्रयाभिन्नः त्वमिति बोधसिद्ध्या। क्रिययोः परस्परम् अन्वय अलाभेन पणिभाष्यसम्मतपदैकवाच्यता न सिद्ध्यतीति आर्षवचनविरोधः दुर्वार एव।
किंच प्रथमान्तार्थमुखस्य धावनक्रियाविशेष्यत्वेन दृशिक्रियायां कर्मत्वावत्तु द्वितीयापत्तेश्च नहि पश्या इत्यत्र तमिति कर्म अध्याहार्यो तथा सति वाक्यभेद प्रसंगः उत्कट धावन क्रिया विशेषस्यैव दर्शन कर्मतया अन्वयस्य प्रतिपिपादयिषितत्वात् अध्याहारे अनन्वयावत्ति दुर्वारा तथा स्वीकारे धावन्तं मृगं पश्या इत्येव प्रयुज्येत तस्मात् प्रकृत्यर्थस्य विशेषत्वमेव ज्ञायम् तदैव पशुमृगो धावति इति घटित वाक्यस्य परिभाष्य सम्मत्य क्रिययोः परस्परम् अन्वयस्य उपपत्तिः सिद्ध्यति अयञ्च अत्र विशेषः पशुमृगो धावति इति भाष्यकारीयप्रयोगः किन्तु अपचतु ओदनं देवदत्तः पश्यति इति शत्रुविधायकसूत्रस्थ नाम लटशत्रुचारचाव प्रथमे समानाधिकरणे इति पाणिनिसूत्रस्थ पणिभाष्यप्रयोगमनुसृत्य जगद्गुरुणा भर्तृहरिणा महाभाष्यव्याख्याने वाक्यपदीये प्रयुक्तोऽयं प्रयोगः पशुमृगो धावति इति किञ्च बहुष्वपि तिगन्तेषु साकाङ्क्षेषु एकवाक्यता इति हरिवचनाच्च तिगन्तद्वयघटितवाक्यम् एवं तिगन्तत्रयघटितवाक्यमपि साध्वेव अस्मिन् पाठे फलव्यापारयोरुभयोरपि विशेषणत्वं विशेष्यत्वञ्च कर्तृकर्मसङ्ख्याकालानां तिङर्थत्वम् एवम् आख्यातार्थविषये नैयायिकानाम् आशयः आख्यातार्थकारस्य धातुर्व्यापारे अन्वयः इति वैयाकरणमतम् प्रकृतिप्रत्यार्थयो प्रत्यार्थस्य प्राधान्यमिति मीमांसकोक्तस्य न्यायस्य विवरणं तस्य औत्सर्गिकत्वञ्च एवमेव पशुमृगो धावति इति अनेकतिगन्तघटितस्थलेषु बोधप्रकारः तत्र महाभाष्यकारस्य वचनप्रामाण्यं वाक्यपदीयकारस्य भर्तृहरेः सम्मतिश्च एते विषयाः अत्र इदानीं विचारिताः